शिवाभिजाजलिः इन्द्रैवैह द्रमदृष्टा यराष्ट्रमुधारय अभिदिष्टप्रदन्यदः अधरेशम् दुशत्रमः इन्द्रैव वृत्रः दृष्टा देवीम् वाजमजनयम् देवाः ताम् विश्वरूपा पशवोपशन्ते सा नो मन्द्रेषमूर्धम् दुहाना धेनुर्वाकस्मानवसत्पतैतो समहार्तोऽस्मित्यनगृह्णन्तो समहार्तोऽस्तु सुप्रदीप्तितमस्तु दध्यास्महव्ये नमसोपसद्य मित्रम् देवम् मित्रधेयन्नोऽस्तु मनोराधानविषावृद्धयन्तः सञ्जीवे मदरदश्च वीराः दीर्घायुष्यमस्तु। ओम शुक्लां भद्रं विष्णुं देवं चतुर्भुजं ध्याकेन्द्रं गुणों शान्तये। ममोपात्तमस्तद्रदक्षेद्वाराजुरी परमेश्वर प्रीत्यर्थम् तदेव लग्नं सुदिनं तदेवादाराफलं चन्द्रफलं तदेव विद्याफलं देवफलं तदेव लक्ष्मीपते देङ्ग्रीं सुरामि शुभाभ्यां शुभे दिने जोपने मुहूर्त्याद्य ब्रह्मणः द्वितीय प्रार्थे स्वेदवराह कल्पे वैवस्वतमन्वन्द्रेष्टाविंशतमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वेदकाब्दे अस्मिन् वर्तमाने व्यापकारिके प्रभवाति सत्याः संवत्सराणां मध्ये क्रोधिनाम संवत्सरे दक्षिणायने कर्कटकमासे शुक्लपक्षे अद्य त्रयोदश्यां सुपतितो वासरः वासरस्तु अद्य भृगुवासरयुक्तायाम् शतभिषन्नक्षत्रयुक्तायाम् शुभयोगविभगणे उन्नविषविशिष्टायामस्यामर्तमानायाम् त्रयोदश्याम् सुपतितोऽस्य यजमानानाम् स्वकुटुम्बानाम् क्षेमस्थैर्यधैर्यदौर्यवीर्यविजयायुः ऐश्वर्याणाम् विवृद्ध्यर्थम् धर्मार्थकाममोक्ष चतुर्विधबलपुरुषासिद्ध्यर्थमिष्टकाम्यासिद्ध्यर्थम् विशेषेण कुழந்தை நட்சத்திரம் வேணுமே